उपमश्रवस्तमम्। ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। ॐ श्रीमहागणाधिपतये नमः। ॐ श्रीसरस्वत्यै नमः। ॐ श्रीवेदपुरुषाय नमः। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरः शुचिः। ॐ आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धिया येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा। प्राजापत्यं पवित्रम् शतोद्यामगुं हिरण्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनीमहे। इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा। जातवेदामोर्जयन्त्या पुनातु। ॐ भूर्भुवः सुवो भूर्भुवः सुवो भूर्भुवः सुवः। आदौ दीपाराधनं कृत्वा ॐ उद्दीप्य स्वजातवेदोपघ्नन्निरतिं मम पशोगुश्च मह्यमावह जीवनं च दिशो दिशा। ॐ भो दीपब्रह्मरूपेण सर्वेषां हृदि संस्थितः अतस्त्वां स्थापयाम्यद्य मदज्ञानमपाकुरु। ॐ अग्निनाग्निः समिध्यते दीपवर्तीरन्यवर्तिना प्रज्वाल्य अग्निनाग्निः समिध्यते कविर्गृहपतिर्युवा हव्यवाड्जुह्वास्यः। ॐ ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम्। ॐ देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमोर्जन्दुहाना धेनुर्वागस्मान्नुपसुष्टुतैदु। अयं मुहूर्तः सुमुहूर्तोऽस्तु। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे तेऽङ्घ्रियुगं स्मरामि। यः शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलम्। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। स्मृते सकल कल्याण भाजनं यत्र जायते। पुरुषस्तमजं नित्यं व्रजामि शरणं हरिम्। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम्। येषां हृदिस्थो भगवान् मङ्गलायतनो हरिः। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः। येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। आपदामपहर्तारं दातारं सर्वसम्पदाम्। लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते। ॐ श्रीवेदभगवते नमः। ॐ श्रीलक्ष्मीनारायणाभ्यां नमः। ॐ उमामहेश्वराभ्यां नमः। ॐ वाणीहिरण्यगर्भाभ्यां नमः। ॐ शचीपुरन्दराभ्यां नमः। ॐ अरुन्धतीवसिष्ठाभ्यां नमः। ॐ श्रीसीतारामाभ्यां नमः। ॐ श्रीराधाकृष्णाभ्यां नमः। ॐ इन्द्राद्यष्टदिक्पालकदेवताभ्यो नमः। ॐ आदित्यादिनवग्रहदेवताभ्यो नमः। ॐ क्षेत्राधिष्ठानदेवताभ्यो नमः। ॐ ग्रामदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ मातापितृभ्यां नमः। ॐ श्रीगुरुभ्यो नमः। ॐ सर्वेभ्यो महाजनेभ्यो नमः। घण्टानादम् आगमार्थं तु देवानां गमनार्थं तु रक्षसाम्। कुरु घण्टारवं तत्र देवताह्वानलाञ्छनम्। आचमनीयम्। ॐ केशवाय केशवाय स्वाहा। ॐ नारायणाय स्वाहा। ॐ माधवाय स्वाहा। ॐ गोविन्दाय नमः। ॐ विष्णवे नमः। ॐ मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। ॐ श्रीधराय नमः। ॐ हृषीकेशाय नमः। ॐ पद्मनाभाय नमः। ॐ दामोदराय नमः। ॐ सङ्कर्षणाय नमः। ॐ वासुदेवाय नमः। ॐ प्रद्युम्नाय नमः। ॐ अनिरुद्धाय नमः। ॐ पुरुषोत्तमाय नमः। ॐ अधोक्षजाय नमः। ॐ नारसिंहाय नमः। ॐ अच्युताय नमः। ॐ जनार्दनाय नमः। ॐ उपेन्द्राय नमः। ॐ हरये नमः। ॐ श्रीकृष्णाय नमः। ॐ ऋग्वेदाय नमः। ॐ यजुर्वेदाय नमः। ॐ सामवेदाय नमः। ॐ अथर्ववेदाय नमः। श्रौताचमनम्। ॐ तत्सवितुर्वरेण्यं स्वाहा। भर्गो देवस्य धीमहि स्वाहा। धियो यो नः प्रचोदयात् स्वाहा। आपोहिष्ठामयो भुवः। भूतोच्चाटनम्। ॐ उत्तिष्ठन्तु भूतपिशाचाः। एते भूमिभारकाः। एतेषामविरोधेन ब्रह्मकर्म समारभे। अपक्रमान्तु भूतानि पिशाचाः सर्वतो दिशम्। सर्वेषामविरोधेन पूजाकर्म समारभे। अपसर्पन्तु ये भूता भूमि संस्थिताः। ये भूता विघ्नकर्तारस्ते नश्यन्तु शिवाग्नया। आसनसंस्कारः। पृथिव्याः मेरुपृष्ठऋषिः कूर्मो देवता सुतलं छन्दः आसने विनियोगः। ॐ पृथ्वी। हि त्वया धृता लोका देवि त्वम् विष्णुना धृता। त्वम् च धारय माम् देवि पवित्रम् कुरु शासनम्। प्राणायामम्। ॐ प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे विनियोगः। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ आपो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवः सुवरो। సంకల్పః। ఇతరుల గురించి చేసేటప్పుడు యజమానస్య ఉపాత్త అని, తన గురించి చేసేటప్పుడు మమోపాత్త అని చెప్పుకోవాలి. ॐ मम यजमानस्य उपात्त समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थम् शिवशम्भोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य ఇక్కడ శ్రీశైలానికి ఏ ప్రదేశంలో ఉంటే ఆ ప్రదేశం చెప్పుకోవాలి. ఆగ్నేయంలో ఉంటే ఆగ్నేయ ప్రదేశే, ఈశాన్యంలో ఉంటే ఈశాన్య ప్రదేశే, నైరుతిలో ఉంటే నైరుతి ప్రదేశే, వాయవ్యంలో ఉంటే వాయవ్య ప్రదేశే, కృష్ణా గోదావర్యోర్మధ్య ప్రదేశే. ఇంట్లో చేసుకుంటే శోభన గృహే అని చెప్పుకోవాలి. లేదా మండపాల్లో చేస్తే ఆ మండపం పేరు చెప్పుకోవాలి. సమస్త దేవతా హరిహర గురు చరణ సన్నిధౌ అస్మిన్ వర్తమాన వ్యావహారిక చాంద్రమానేన ప్రభవాది షష్ఠీ సంవత్సరాణా మధ్యే. మీరు పూజ చేసే రోజు ఏ సంవత్సరము ఉంటే, ఏ అయనం ఉంటే, ఏ ఋతువు ఉంటే, ఏ మాసము, ఏ పక్షము, ఏ తిథి, ఏ రోజు అయితే ఆయా పేర్లు చెప్పుకోవాలి. అముక సంవత్సరే అముక అయనే అముక ఋతౌ అముక మాసే అముక పక్షే అముక తిథౌ అముక వాసరే శుభ నక్షత్రే శుభయోగే శుభకరణే ఏవం గుణ విశేషణ విశిష్టాయాం శుభతిథౌ. పురుషులైతే గోత్రోద్భవస్య నామధేయస్య అని చెప్పుకోవాలి. స్త్రీలైతే గోత్రోద్భవాయాః నామధేయాయాః అని చెప్పుకోవాలి. అముక గోత్రోద్భవస్య అముక నామధేయస్య అముక గోత్రోద్భవ భవాయాః అముక నామధేయాయాః అస్మాకం సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం పుత్రపౌత్రాభివృద్ధ్యర్థం సర్వదా సర్వకార్యేషు దిగ్విజయ సిద్ధ్యర్థం అఖండ దుర్గా లక్ష్మీ సరస్వతీనాం అనుగ్రహ సిద్ధ్యర్థం ఇహ జన్మని పూర్వజన్మని జన్మాంతరేషు కాయిక వాచిక మానసిక కృతానాం జ్ఞాతకృతానాం అజ్ఞాతకృతానాం సమస్త దోషాణాం పరిహారద్వారా మమ జన్మలగ్నవశాత్ నామలగ్నవశాత్ జన్మనక్షత్రవశాత్ నామనక్షత్రవశాత్ చ సంభావితానాం అష్టమ శని అర్ధాష్టమ శని కుజగ్రహ కాలసర్పాది దోషాణాం పరిహారద్వారా ఆదిత్యాది నవగ్రహాణాం ఏ ఏ గ్రహాः. अरिष्टस्थानेषु स्थिताः तेषाम् ग्रहाणाम् सर्वारिष्टपरिहारद्वारा शुभफलावाप्त्यर्थम् ये ये ग्रहाः शुभस्थानेषु स्थिताः तेषाम् ग्रहाणाम् अत्यन्त अनुकूलत्वसिद्ध्यर्थम् मनोभीष्टसिद्ध्यर्थम् धनधान्याभिवृद्ध्यर्थम् समस्तत्रयस्त्रिंशत्कोटिदेवतानुग्रहद्वारा गृहे ग्रामे सर्वमङ्गलावाप्त्यर्थम् श्री भवानी शङ्कर स्वामि देवतामुद्दिश्य श्री भवानी शङ्कर स्वामि देवता प्रीत्यर्थम् यावच्छक्ति ध्यान आवाहनादि षोडशोपचार पूजां करिष्ये। कलशपूजा। ॐ कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रिता मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो चतुर्वेदः सामवेदो ह्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशां समाश्रिताः आयान्तु देवपूजार्थम् दुरितक्षयकारकाः गङ्गे च यमुने कृष्णे गोदावरि सरस्वती नर्मदे सिन्धु कावेर्यौ जलेऽस्मिन् सन्निधिं कुरु। कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष देवम् आत्मानं च सम्प्रोक्ष। आदौ निर्विघ्नपरिसमाप्त्यर्थम् श्रीमहागणाधिपति पूजां करिष्ये। गणपति पूजा। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतानः शृण्वन्नोतिभिः सीदसादनम्। ॐ ध्यायेद्गजाननं देवं तप्तकाञ्चनसन्निभम् चतुर्भुजं महाकायं सर्वाभरणभूषितम्। ॐ श्रीमहागणाधिपतये नमः। ध्यायामि। अत्रागच्छ जगद्वन्द्य सुरराजार्चितेश्वर अनाथनाथ सर्वज्ञ गौरी गर्भसमुद्भव। ॐ श्रीमहागणाधिपतये नमः। आवाहयामि। आवाहनं समर्पयामि। मौक्तिकैः पुष्यरागैश्च नानारत्नैर्विराजितम् रत्नसिंहासनं चारु प्रीत्यर्थं प्रतिगृह्यता। ॐ श्रीमहागणाधिपतये नमः। नवरत्नखचित हेमसिंहासनं समर्पयामि। गजवक्त्र नमस्तेऽस्तु सर्वाभीष्टप्रदायक भक्त्या पाद्यं मया दत्तं गृहाण द्विरदानना। ॐ श्रीमहागणाधिपतये नमः। पादयोः पाद्यं पाद्यं समर्पयामि। गौरीपुत्र नमस्तेऽस्तु शङ्करप्रियनन्दन गृहाणार्घ्यं मया दत्तं गन्धपुष्पाक्षतैर्युतम्। ॐ श्रीमहागणाधिपतये नमः। हस्तयोः अर्घ्यमर्घ्यं समर्पयामि। अनाथनाथ सर्वज्ञ गीर्वाणवरपूजिता गृहाणाचमनं देव तुभ्यं दत्तं मया प्रभो। ॐ श्रीमहागणाधिपतये नमः। मुखे आचमनीयं समर्पयामि। ॐ आपोहिष्ठामयो भुवः तान ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतमो रसः तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवः यस्य क्षयाय जन्मथा आपो जनयथा च नः। ॐ श्रीमहागणाधिपतये नमः। शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरं शुद्धाचमनीयं समर्पयामि। ॐ अभिवस्त्रा सुवसनान्यर्षाभिधेनो सुदुघाः पूयमानाः अभिचन्द्रा भर्तवे नो हिरण्या भृष्वान् रथिनो देव सोमा। ॐ श्रीमहागणाधिपतये नमः। वस्त्रयुग्मं समर्पयामि। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यः सहजं पुरस्तात् आयुष्यमग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। ॐ श्रीमहागणाधिपतये नमः। यज्ञोपवीतं समर्पयामि। ॐ गन्धद्वारान् दुराधर्षान् नित्यपुष्टान् करीषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम्। श्रीगन्धं चन्दनोन्मिश्रं कर्पूरेण सुसंयुतम् विलेपनं सुरश्रेष्ठ प्रीत्यर्थं प्रतिगृह्यता। ॐ श्रीमहागणाधिपतये नमः। गन्धं समर्पयामि। श्रीर्मे भजतु, अलक्ष्मीर्मे नश्यतु। ॐ श्रीमहागणाधिपतये नमः। गन्धस्योपरि कुङ्कुमं समर्पयामि। ॐ आयने ते परायणे दूर्वारोहन्तु पुष्पिणीः गदाश्च पुण्डरीकानि समुद्रस्य गृहा इमे। ॐ श्रीमहागणाधिपतये नमः। गन्धस्योपरि अलङ्करणार्थम् अक्षतान् समर्पयामि। अथ पुष्पैः पूजयामि। ॐ सुमुखाय नमः। ॐ एकदन्ताय नमः। ॐ कपिलाय नमः। ॐ गजकर्णकाय नमः। ॐ लम्बोदराय नमः। ॐ विकटाय नमः। ॐ विघ्नराजाय नमः। ॐ गणाधिपाय नमः। ॐ धूम्रकेतवे नमः। ॐ गणाध्यक्षाय नमः। ॐ फालचन्द्राय नमः। ॐ गजाननाय नमः। ॐ वक्रतुण्डाय नमः। ॐ शूर्पकर्णाय नमः। ॐ हेरम्बाय नमः। ॐ स्कन्दपूर्वजाय नमः। ॐ मूषिकवाहनाय नमः। ॐ मोदकहस्ताय नमः। ॐ चामरकर्णाय नमः। ॐ विलम्बितसूत्राय नमः। ॐ वामनरूपाय नमः। ॐ ईश्वरपुत्राय नमः। ॐ वरसिद्धिविनायकाय नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। ॐ श्रीमहागणाधिपतये नमः। नानाविधपरिमलपत्रपुष्पाक्षताञ्जलिं समर्पयामि। धूपम्। ॐ वनस्पत्युद्भवैर्दिव्यैर्नानागन्धैः सुसंयुतः आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। ॐ श्रीमहागणाधिपतये नमः। धूपमाघ्रापयामि। दीपम्। साज्यं त्रिवर्ति संयुक्तं वह्निना योजितं प्रियम् गृहाण मङ्गलं दीपं त्रैलोक्यतिमिरापः। भक्त्या दीपं प्रयच्छामि देवाय परमात्मने। त्राहि मां नरकाद्घोरात् दिव्यज्योतिर्नमोऽस्तु ते। ॐ श्रीमहागणाधिपतये नमः। दीपं दर्शयामि। धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि। नैवेद्यम्। नैवेद्यं षड्रसोपेतं फलमोदकसंयुतम्। भक्ष्यभोज्यसमायुक्तम् प्रीत्यर्थम् प्रतिगृह्यताम्। ॐ श्रीमहागणाधिपतये नमः। महानैवेद्यम् समर्पयामि। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। सत्यन्वर्तेन परिषिञ्चामि। अमृतमस्तु, अमृतोपस्तरमसि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। अमृतापिधानमसि। उत्तरापोषणं समर्पयामि। हस्तौ प्रक्षालयामि, पादौ प्रक्षालयामि, शुद्धाचमनीयं समर्पयामि। ताम्बूलम्। ॐ पूगीफलैः सकर्पूरैर्नागवल्लीदलैर्युतम् मुक्ताचूर्णसमायुक्तम् ताम्बूलम् प्रतिगृह्यताम्। ॐ श्रीमहागणाधिपतये नमः। ताम्बूलम् समर्पयामि। नीराजनम्। ॐ हिरण्यपात्रम् मधो पूर्णम् दधाति मधव्योऽसानीति। एकदा ब्रह्मण उपहरति, एकदैव यजमान आयुस्तेजो दधाति। ॐ श्रीमहागणाधिपतये नमः। नीराजनम् समर्पयामि। मन्त्रपुष्पम्। ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो हेरम्बस्कन्दपूर्वजः। षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। ॐ श्रीमहागणाधिपतये नमः। सुवर्णमन्त्रपुष्पम् समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। पुण्योऽहम् पुण्यकर्माहम् पुण्यात्मा पुण्यसम्भव त्राहि माम् कृपया देव शरणागतवत्सल। अन्यथा शरणम् नास्ति, त्वमेव शरणम् मम। तस्मात् कारुण्यभावेन रक्ष रक्ष गणाधिप। ॐ श्रीमहागणाधिपतये नमः। आत्मप्रदक्षिणनमस्कारान् समर्पयामि। यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनम् सम्पूर्णता याति सद्यो वन्दे गणाधिपम्। मन्त्रहीनम् क्रियाहीनम् भक्तिहीनम् गणाधिप यत्पूजितम् मया देव परिपूर्णम् तदस्तु ते। अनया ध्यानावाहनादि षोडशोपचार पूजया भगवान् सर्वात्मकः श्रीमहागणाधिपति सुप्रीता सुप्रसन्नो वरदो भवतु। उत्तरे शुभकर्मण्यविघ्नमस्तु। श्रीमहागणाधिपति प्रसादम् शिरसा गृह्णामि। ॐ शिवषोडशोपचारपूजा। ॐ ध्यानम्। वन्दे शम्भुमुमापतिं सुरगुरुं वन्दे जगत्कारणम्, वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिम्, वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियम्, वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। ॐ श्रीभवानीशङ्करस्वामिने नमः। ध्यायामि। ॐ। नमस्ते रुद्रमन्यव उतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। ॐ आगच्छ देव देवेश मर्त्यलोकहितेच्छया क्रियमाणां मया पूजां गृहाण सुरसत्तमा। ॐ श्री भवानी शङ्करस्वामिने नमः। आवाहयामि। या त इषुः शिवतमा शिवम् बभूव ते धनुः शिवा शरव्याया तव तया नो रुद्रमृडया। नानारत्नसमायुक्तम् हेमपत्रप्रभामयम् आसनम् त्वम् गृहाणेश देवेश अगजापते। ॐ श्री भवानी शङ्करस्वामिने नमः। नवरत्नखचित हेम सिंहासनम् समर्पयामि। ते रुद्र शिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशी। गङ्गाजलं समानीतं सुगन्धद्रव्यसंयुतम् पाद्यं त्वं प्रतिगृह्णीष्व देव देव नमोऽस्तु ते। ॐ श्री भवानी शङ्करस्वामिने नमः। पादयोः पाद्यं पाद्यं समर्पयामि। यामिषुं गिरिशन्धहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसेः पुरुषं जगत्। सुगन्धपुष्पप्रकरैः सुवासितैर्वियन्नदी शीतलवारिभिः शुभैः त्रिलोकनाथार्तिहरार्घ्यमादरात् गृहाण मृत्युञ्जय सर्ववन्दिता। ॐ श्री भवानी शङ्करस्वामिने नमः। हस्तयोः अर्घ्यमर्घ्यं समर्पयामि। शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असद। कुसुमाक्षत सम्मिश्रम् प्रसन्नामुपरिप्लुतम् आचम्यतां सुरश्रेष्ठ भूतेश करुणानिधे। ॐ श्री भवानी शङ्करस्वामिने नमः। आचमनीयं समर्पयामि। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहिगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। पयोदधिघृतम् चैव शर्करा मधुसंयुतम् पञ्चामृतेन स्नपनम् क्रियताम् परमेश्वर। ॐ श्री भवानी शङ्करस्वामिने नमः। पञ्चामृतस्नानं समर्पयामि। ఇక్కడ రుద్ర నమక చమకములతో అభిషేకము చేయవలెను. असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेडीमहे। गङ्गादि सर्वतीर्थेभ्यस्तोयमेतत् सुनिर्मलम् आनीतन्तु मया देव स्नानार्थं प्रतिगृह्यताम्। ॐ श्री भवानी शङ्करस्वामिने नमः। शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरम् आचमनीयं समर्पयामि। वस्त्रम्। असौ यो सर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। ग्रथितान्नवरत्नैश्च मेखलान् त्रिगुणीकृताम् अर्पयामि महादेव गृहाण महताम्बर। ॐ श्री भवानी शङ्करस्वामिने नमः। वस्त्रयुग्मं समर्पयामि। यज्ञोपवीतम्। उतैनं विश्वा भूतानि सदृष्टो मृडयादिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। वेदमन्त्रैः समायुक्तं ब्रह्म विष्णु शिवात्मकम् उपवीतं प्रयच्छामि गृहाण त्वं सदाशिव। ॐ श्री भवानी शङ्करस्वामिने नमः। यज्ञोपवीतं समर्पयामि। गन्धम् अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोर्जा दिव्यसिन्धूरकर्पूरमृगनाभिसमन्वितम् सकुङ्कुमं पीतगन्धं ललाटे धारयानघ। ॐ श्री भवानी शङ्करस्वामिने नमः। गन्धं समर्पयामि, कुङ्कुमं समर्पयामि। पुष्पम् याश्च देहस्थ इषवः पराता भगवो वप अवतत्य धनुस्त्वगुं सहस्राक्षशते शुधे। माल्यादीनि सुसन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। ॐ श्री भवानी शङ्करस्वामिने नमः। पुष्पाणि समर्पयामि। अथाङ्गपूजा। ॐ शिवाय नमः। पादौ पूजयामि। ॐ शर्वाय नमः। गुल्फौ पूजयामि। ॐ रुद्राय नमः। जानुनी पूजयामि। ॐ ईशानाय नमः। जङ्घे पूजयामि। ॐ परमात्मने नमः। ऊरूं पूजयामि। ॐ हराय नमः। जघनं पूजयामि। ॐ ईश्वराय नमः। गुह्यं पूजयामि। ॐ स्वर्णरेतसे नमः। कटिं पूजयामि। ॐ महेश्वराय नमः। नाभिं पूजयामि। ॐ परमेश्वराय नमः। उदरं पूजयामि। ॐ स्फटिकाभरणाय नमः। वक्षस्थलं पूजयामि। ॐ त्रिपुरहन्त्रे नमः। बाहून् पूजयामि। ॐ सर्वास्त्रधारिणे नमः। हस्तान् पूजयामि। ॐ नीलकण्ठाय नमः। कण्ठं पूजयामि। ॐ वाचस्पतये नमः। मुखं पूजयामि। ॐ त्र्यम्बकाय नमः। नेत्राणि पूजयामि। ॐ फालचन्द्राय नमः। ललाटं पूजयामि। ॐ गङ्गाधराय नमः। जटामण्डलं पूजयामि। ॐ सदाशिवाय नमः। शिरः पूजयामि। ॐ सर्वेश्वराय नमः। सर्वाण्यङ्गानि पूजयामि। ॐ निधनपतये नमः। ॐ निधनपदान्तिकाय नमः। ॐ ऊर्ध्वाय नमः। ॐ ऊर्ध्वलिङ्गाय नमः। ॐ हिरण्याय नमः। ॐ हिरण्यलिङ्गाय नमः। ॐ सुवर्णाय नमः। ॐ सुवर्णलिङ्गाय नमः। ॐ दिव्याय नमः। ॐ दिव्यलिङ्गाय नमः। ॐ भवाय नमः। ॐ भवलिङ्गाय नमः। ॐ शर्वाय नमः। ॐ शर्वलिङ्गाय नमः। ॐ शिवाय नमः। ॐ शिवलिङ्गाय नमः। ॐ ज्वलाय नमः। ॐ ज्वललिङ्गाय नमः। ॐ आत्माय नमः। ॐ आत्मलिङ्गाय नमः। ॐ परमाय नमः। ॐ परमलिङ्गाय नमः। एतत् सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रम् पवित्रम्। ॐ भवाय देवाय नमः। अर्कपुष्पं समर्पयामि। ॐ शर्वाय देवाय नमः। चम्पकपुष्पं समर्पयामि। ॐ ईशानाय देवाय नमः। नागपुष्पं समर्पयामि। ॐ पशुपतये देवाय नमः। नन्द्यावर्तपुष्पं समर्पयामि। ॐ रुद्राय देवाय नमः। पाटलपुष्पं समर्पयामि। ॐ उग्राय देवाय नमः। बृहतीपुष्पं समर्पयामि। ॐ भीमाय देवाय नमः। करवीरपुष्पं समर्पयामि। ॐ महते देवाय नमः। द्रोणपुष्पं समर्पयामि। ॐ भवस्य देवस्य पत्न्यै नमः। अर्कपुष्पं समर्पयामि। ॐ शर्वस्य देवस्य पत्न्यै नमः। चम्पकपुष्पं समर्पयामि। ॐ ईशानस्य देवस्य पत्न्यै नमः। नागपुष्पं समर्पयामि। ॐ पशुपतेर्देवस्य पत्न्यै नमः। नन्द्यावर्तपुष्पं समर्पयामि। ॐ रुद्रस्य देवस्य पत्न्यै नमः। पाटलपुष्पं समर्पयामि। ॐ उग्रस्य देवस्य पत्न्यै नमः। बृहतीपुष्पं समर्पयामि। ॐ भीमस्य देवस्य पत्न्यै नमः। करवीरपुष्पं समर्पयामि। ॐ महतो देवस्य पत्न्यै नमः। द्रोणपुष्पं समर्पयामि। श्रीशिवाष्टोत्तरशतनामावली। ॐ शिवाय नमः। ॐ महेश्वराय नमः। ॐ शम्भवे नमः। ॐ पिनाकिने नमः। ॐ शशिशेखराय नमः। ॐ वामदेवाय नमः। ॐ विरूपाक्षाय नमः। ॐ कपर्दिने नमः। ॐ नीललोहिताय नमः। ॐ शङ्कराय नमः। ॐ शूलपाणये नमः। ॐ खट्वाङ्गिने नमः। ॐ विष्णुवल्लभाय नमः। ॐ शिपिविष्टाय नमः। ॐ अम्बिकानाथाय नमः। ॐ श्रीकण्ठाय नमः। ॐ भक्तवत्सलाय नमः। ॐ भवाय नमः। ॐ शर्वाय नमः। ॐ त्रिलोकेशाय नमः। ॐ शितिकण्ठाय नमः। ॐ शिवाप्रियाय नमः। ॐ उग्राय नमः। ॐ कपालिने नमः। ॐ कामारये नमः। ॐ अन्धकासुरसूदनाय नमः। ॐ गङ्गाधराय नमः। ॐ ललाटाक्षाय नमः। ॐ कालकालाय नमः। ॐ कृपानिधये नमः। ॐ भीमाय नमः। ॐ परशुहस्ताय नमः। ॐ मृगपाणये नमः। ॐ जटाधराय नमः। ॐ कैलासवासिने नमः। ॐ कवचिने नमः। ॐ कठोराय नमः। ॐ त्रिपुरान्तकाय नमः। ॐ वृषाङ्गाय नमः। ॐ वृषभारूढाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ सामप्रियाय नमः। ॐ सर्वमयाय नमः। ॐ त्रयीमूर्तये नमः। ॐ अनीश्वराय नमः। ॐ सर्वज्ञाय नमः। ॐ परमात्मने नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ हविषे नमः। ॐ यज्ञमयाय नमः। ॐ सोमाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ सदाशिवाय नमः। ॐ विश्वेश्वराय नमः। ॐ वीरभद्राय नमः। ॐ गणनाथाय नमः। ॐ प्रजापतये नमः। ॐ हिरण्यरेतसे नमः। ॐ दुर्धर्षाय नमः। ॐ गिरीशाय नमः। ॐ गिरीशाय नमः। ॐ अनघाय नमः। ॐ भुजङ्गभूषणाय नमः। ॐ भर्गाय नमः। ॐ गिरिधन्विने नमः। ॐ गिरिप्रियाय नमः। ॐ कृतिवाससे नमः। ॐ पुरारातये नमः। ॐ भगवते नमः। ॐ प्रमथाधिपाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सूक्ष्मतनवे नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरवे नमः। ॐ व्योमकेशाय नमः। ॐ महासेनजनकाय नमः। ॐ चारुविक्रमाय नमः। ॐ रुद्राय नमः। ॐ भूतपदये नमः। ॐ स्थाणवे नमः। ॐ अहिर्बुद्ध्याय नमः। ॐ दिगम्बराय नमः। ॐ अष्टमूर्तये नमः। ॐ अनेकात्मने नमः। ॐ सात्विकाय नमः। ॐ शुद्धविग्रहाय नमः। ॐ शाश्वताय नमः। ॐ खण्डपर्शवे नमः। ॐ अजाय नमः। ॐ पाशविमोचनाय नमः। ॐ मृडाय नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। ॐ महादेवाय नमः। ॐ अव्ययाय नमः। ॐ हरये नमः। ॐ पूषदन्तभिदे नमः। ॐ अव्यग्राय नमः। ॐ दक्षाध्वरहराय नमः। ॐ हराय नमः। ॐ भगनेत्रभिदे नमः। ॐ अव्यक्ताय नमः। ॐ सहस्राक्षाय नमः। ॐ सहस्रपदे नमः। ॐ अपवर्गप्रदाय नमः। ॐ अनन्ताय नमः। ॐ तारकाय नमः। ॐ परमेश्वराय नमः। ॐ श्री भवानी शङ्करस्वामिने नमः। नानाविधपरिमलपत्रपुष्पाक्षताञ्जलिं समर्पयामि। नमस्करोमि। धूपम् निशीर्य शल्यानां मुखा शिवो नः सुमना भव। विद्यन्धनुः कपर्दिनो विशल्यो बाणवागुं हुता। ॐ धूरसि धूर्वधूर्वन्तं धूर्वतयोऽस्मात् धूर्वतितं धूर्वयं वयं धूर्वामः। ॐ श्री भवानी शङ्करस्वामिने नमः। धूपमाघ्रापयामि। दीपम् अनेशन्नस्येषव आभुरस्य निषङ्गतिः या ते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः। साज्यं त्रिवर्ति संयुक्तं वह्निना योजितं मया। गृहाण मङ्गलं दीपं त्रैलोक्यतिमिरापः। भक्त्या दीपं प्रयच्छामि देवाय परमात्मने। त्राहि मां नरकाद्घोराद् दिव्यज्योतिर्नमोऽस्तु ते। ॐ श्री भवानी शङ्कर स्वामिने नमः। दीपं दर्शयामि। नैवेद्यम् तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधायानातताय धृष्णवे। ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं त्वत्तेन परिषिञ्चामि। अमृतमस्तु अमृतोपस्तरणमसि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ परब्रह्मणे स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। हस्तौ प्रक्षालयामि, पादौ प्रक्षालयामि, शुद्धाचमनीयं समर्पयामि। ताम्बूलम् उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। ॐ पूगीफलैः सकर्पूरैर्नागवल्लीदलैर्युतम् मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यताम्। ॐ श्री भवानी शङ्कर स्वामिने नमः। ताम्बूलं समर्पयामि। नीराजनम् अथो य इषुधिस्तवारे अस्मन्निधेहितम्। ॐ अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ॐ श्री भवानी शङ्कर स्वामिने नमः। नीराजनं समर्पयामि। नीराजनान्ते शुद्धम् आचमनीयं समर्पयामि। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महा देवाय नमः। ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ श्री भवानी शङ्कर स्वामिने नमः। वेदोक्त सुवर्ण दिव्य मन्त्र पुष्पाक्षताञ्जलिं समर्पयामि। नमस्करोमि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रणश्यन्ति प्रदक्षिणपदे पदे। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सदाशिव यत्पूजितं मया देव परिपूर्णं तदस्तु ते। अनया ध्यानावाहनादि षोडशोपचार पूर्वक समस्तराजोपचार शक्त्युपचार भक्त्युपचार पूजया भगवान् सर्वात्मकः श्री भवानी शङ्कर स्वामी सुप्रीतः सुप्रसन्नो वरदो भवतु। ॐ सहनावतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः।